हेजैकसभा आशुगाः सप्रथसभां मे गोपाय हेतसभ्याः सभासतः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् कर्पूरानन्दमङ्गल दिव्यनीराजनं दर्शयामि श्रियः कान्ताय कल्याणनिधये निधये अर्दिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् गोविन्द गोविन्द श्रीरंगधामेश्वरीं दासीभूतसमस्तदेवन्तां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धयो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतिमुद्राङ्करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् दिव्यसुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवी शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी आत्मप्रदक्षिण नमस्कारान् समर्पयामि चित्रमाच्छादयामि चामराभ्यां वीजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकान् आरोहयामि अश्वान् आरोहयामि गजान् आरोहयामि समस्तराजोपचार देवोपचार शक्त्योपचार भक्त्योपचार मंत्रोपचार तंत्रोपचार पूजा समर्पयामि यस्य स्मृत्या नामोक्तिदोः पूजा क्रियादिषु न्यूनं संपूर्ताय सद्यो वन्दे तमुच्युतं नमस्कारं చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తుతే